श्रूयते दृश्यते खलु श्रीचरण? आमां नारायण। सर्वेषाम् अन्येषां मैक् म्यूट् वर्तते। यदा किञ्चित् प्रष्टुमिच्छन्ति स्वकीयं मैक् आन् कृत्वा पुनः प्रश्नान् पृच्छन्ति। अन्यस्मिन् काले मैक् म्यूट् कृत्वा स्थापयन्ति। केवलं श्रीचरणानां मैक् एव उद्घाटितं भवति। श्रीचरणा एव। ओम विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन् आत्मनि मायया बहिर्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। ओम यः अस्माभिः इच्छाया प्रथमा त्रुटिः इति एनम् अधिकृत्य इच्छाया प्रथमा त्रुटिः कासु कासु अवस्थासु उपलभ्यते इत्यस्य विवेचनं विहितम्। अद्य तस्यैव उपब्रह्मणं क्रियते। केषाञ्चिन् मते किञ्चिदुच्छूनतां सैव महद्भिः कैश्चिदुच्यते तस्य इच्छा कार्यतां याता यया स्वेच्छः स जायते। सः परमेश्वरः यदानीं स्वेच्छया सृष्टुकामः भवति तदानीं तस्यैव इच्छाया त्रुटिः अस्माभिः पुरा प्रोक्तं तस्यैव उच्छूनता किंचित उच्छूनता कैश्चित् उच्छूनता तस्य इच्छाया त्रुटिः इत्यस्य उच्छूनता इति अभिधानं क्रियते। औन्मुखस्य च आभोगः स्थूल स्वेच्छा व्यवस्थिता नैचान् मुख्य प्रसंगेन शिवः स्थूलत्वभाक् क्वचित्। औन्मुख्यं यः अस्माभिः मीमांसितम्। औन्मुख्यं किं भवति? यदा निस्तरङ्गस्य जलस्य तरंगितां गच्छतः सूक्ष्मः पूर्वं कंपः औन्मुख्यरूपं पाणेः मुष्टितां गच्छतः पूर्वः सूक्ष्मः कंपो दृश्यते। यथा बोधस्य स्वरूपस्थस्य पूर्णस्य विसर्जनां प्रति अभिलाषमात्ररचना योग्यतायाः यः प्रथमो विकासः प्रवृत्त्यारम्भः तद् औन्मुख्यं चक्षते। यह अस्माभिः विस्तरेण मीमांसितम्। प्रवृत्त्यारम्भश्च निवृत्तौ अपि अभेदाख्य अतिधर्मत्वेन तस्याः प्रतनात् तस्यैव औन्मुख्यस्य प्रवृत्त्यारम्भ तत् औन्मुख्यं प्रथमः विकासः इत्यपि कथ्यते कैश्चित्। प्रवृत्त्यारम्भश्च निवृत्तौ अपि अभेदाख्य अतिधर्मत्वेन तस्याः प्रतनात् तस्याः निवृत्तौ अपि अभेदाख्यधर्मेण तस्य एनं केचन भिन्न भिन्नतया सा इच्छाया प्रथमा त्रुटिः औन्मुख्यं भिन्न भिन्नतया प्रतिपाद्यन्ते। तो सर्वेषां मतम् एकैकं कृत्वा अनुदितम्। जी। औन्मुख्यं कैश्चिदुच्यते। गोस्तनात् पातनात् क्षीरे विकारस्तत एव हि न क्षीरमित्येव व्यवदेशोऽस्ति तत्क्षणात्। तेन शिवस्य स्थौल्यं वस्तुतः शिरस्य स्थौल्यं शिवस्य स्थौल्यम् आस्यानं तेन न भवति। शिवः यथावत् तिष्ठति नापि तदात्मता प्रथा भ्रान्ति इति सर्वमुक्तं टीकायां। तस्य निवृत्तेः तस्य प्रसरदशायां शिवस्य स्थौल्यं न जायते। द्वितीयः प्रतिबिम्बकल्पैर्भावनैर् अनाधिक्यात् तस्य तदात्मता प्रथा ये स्थौल्यं कथं न भवति अस्य हेतुः प्रतिबिम्बकल्पैर्भावनैर् अनाधिक्यात्। तत्र प्रतिबिम्बकल्पः चिदात्मनः प्रतिबिम्बकल्पः यः इच्छायाः प्रसरः तेन शिवस्य स्थौल्यं न भवति। शिवे स्थूलता न आयाति नापि तदात्मतया भ्रांतिः तदात्मता प्रथा भ्रांतिः शिवस्य न भवति। अतः भ्रमः न भवति
और स्थौल्यम शिवस्य, स्थौल्यम नाम परिणामित्वम्। अच्छा। गोस्तनात् पाततः क्षीरे विकारस्तत एव हि न च क्षीरम् इत्येष व्यपदेशोऽस्ति तत्क्षणम्। इदानीं गौः दुग्धं गोस्तनात् बहिर्निस्सरति, तो क्षीरेः विकारस्ततः आरभ्यते, किन्तु तत् क्षीर व्यतिरिक्तं किमपि न भवति, क्षीर एव भवति। गौस्तनात् यदानीं निर्गच्छति तदानीं तदानीं विकारे सति अपि, यतोहि गौस्तनात् पातनात् पूर्वं गौ एव वर्तते, महाभाष्ये भी वर्तते। गौ विक्रियन्ते, गावः विक्रियन्ते, तिलाः इत्यादिवत् तत्र गौ यावत् स्तनात् बहिर्न निर्गच्छति, स्तनात् इदानीं स्तनात् बहिर्निपतति तदानीं तस्य विकारस्तु आरभ्यते, किन्तु गौ एव तस्य क्षीर इति संज्ञा भवति, अन्यत् किमपि न भवति। न च न क्षीरमिति व्यपदेशः, तत्क्षणं क्षीरः नास्ति इति व्यपदेशः न भवति, किन्तु क्षीर एव भवति। तद्वत् शिवस्य आश्यानत्वं स्थौल्यं न भवति। अग्रे क्रियते। गौस्तनात् पाततः क्षीरे विकारस्तत एव तदनन्तरम् एव एवं उन्मुख्यमिच्छायां तावत् यावत् परामर्शैक्य तावत् न तत्र परामर्शः। एवं औन्मुख्यम इच्छायां मुक्तम्, इच्छायाः औन्मुख्यम मुक्तम्। आदौ इच्छाया प्रथमा त्रुटिः, इच्छा परिभाषिता, तदनन्तरम् औन्मुख्यम परिभाष्य गोस्तनात् न च तत्क्षणं तत्र न क्षीर परामर्शः। यावत् परामर्शैक्यं तावत् सर्वदैक्यम् एव। स्पष्टं जातं? गोस्तनात् पातात् क्षीरे विकारः, तत एव तदनन्तरमेव इत्युक्ते न च तत्क्षणं तत्र न क्षीरपरामर्शः। क्षीरे विकारः न भवति। क्षीरे विकारः तदनन्तरम् एव दध्याद्याकारेण परिणामः गोस्तनात् पातात् भवति। यदानीं गोस्तनात् निर्गच्छति तदानीमेव विकारः, तत्क्षणात् न भवति। अतएव यावत् न परिणमते, यावद् विकारः न जायते, तावत् क्षीर एव संज्ञा भवति, अन्यत् किमपि नहीं। एवं परमेश्वर एव इच्छाद्याकारेण औन्मुख्येन यदानीं सृष्ट्यादि आकारेण स्फुरति, तदानीं तस्मिन् आश्यानत्वं शिवव्यतिरिक्तं प्रसरदशायाम् अपि शिवव्यतिरिक्तम् अन्यत् किमपि न भवति। शिवः शिव एव तिष्ठति इत्यस्य अभिप्रायः। स्पष्टं? स्पष्टं स्पष्टं। यत इच्छति तज्ज्ञातुं कर्तुं वा स्वेच्छया क्रिया, तस्याः पूर्वापरौ भागौ कल्पनीयौ पुरा हि या। यत इच्छति यस्मात् ईश्वरः ज्ञातुं कर्तुं वा इति यदिच्छति लक्षणायाम् इच्छालक्षणां क्रियां ज्ञातुम् इच्छति। यदिच्छति अर्थात् यदानीम् इच्छाशक्तिवान् भवति, ज्ञातुं ज्ञानशक्त्याः युज्यते, कर्तुं वा क्रियाशक्त्या युज्यते, स्वेच्छया क्रिया, तस्याः पूर्वापरौ भागौ कल्पनीयौ पुरा हि सा, पुरा हि या। तत्कर्म निर्वृत्ति प्राप्तिर औन्मुख्यम तद विकासिता। इच्छायाः यदानीं ईश्वरः ज्ञातुं कर्तुं वा यदि इच्छति, इदानीम् औन्मुख्यम इच्छायाम् उपपादयन् उक्तम्। इदानीम् औन्मुख्यम् इत्येव विशदायते। औन्मुख्यं कदानीम् उपलभ्यते? तो यस्मात् ईश्वरः ज्ञातुं कर्तुं वा इच्छति, तस्याः पूर्वापरो भागो, ज्ञानात् इच्छायाः पूर्वभागः, ज्ञानात् पूर्वभागः, और कर्तृचिकीर्षायाः पूर्वभागः, और इच्छायाः अनन्तरं, ज्ञानस्य अनन्तरं, और चिकीर्षायाः कर्तुं वा स्वेच्छया क्रिया, इच्छापूर्वकं या क्रिया भवति सा चिकीर्षा एव। तस्य अनन्तरं पूर्वापरौ भागौ कल्पनीयौ। तत्कर्म पूर्वभागे औन्मुख्यं, पूर्वभागे औन्मुख्यम्, अनन्तरभागे विकासिता इति वक्तव्यं वा? विकासिता, तद्विकासिता, पूर्वभागे औन्मुख्यम्,
औन्मुख्यं कथं विकास्यते, औन्मुख्यम् इत्यस्य विशदः कथम् उत्पाद्यते। इच्छा ज्ञान क्रिया इत्यस्य पूर्वं पश्चाच्च यद् भवति तत् चिन्तितव्यं, तत् विमृष्टव्यं, कल्पनीयौ पुराहिता। औन्मुख्यं तद् औन्मुख्यं तद्विकासिता। औन्मुख्यं तद् विकासितम्। तत्कर्म निवृत्तिप्रो अनन्तरं हि तत् कार्ये ज्ञान दर्शन दर्शनशक्तिता। शक्तिता। तस्य पूर्वं यदि अनवच्छिन्ना निवृत्ति मात्रम आनंद शक्ति रीति यावत् तदोन्मुख्यं विकासिता चिदास्था प्रविकास इत्युक्तम्। औन्मुख्यं तदोन्मुख्यं विकासिताः गुणभूतैरवयवैः समूह क्रमजन्मनां बुद्ध्या प्रकल्पिता भेदः क्रियेति व्यपदिश्यते। अत्र टिप्पण्यां क्रिया कथं भवति इति मीमांसितं। तो चिदास्था चिदवस्था चिति यद् अवस्थानं भवति तत् यदा औन्मुख्यं विकास्यते क्रियायाः ज्ञानस्य इच्छायाः पूर्वं ज्ञातव्यं, पूर्वं चिन्तितव्यं, कल्पनीयं, पश्चाच्च कल्पितव्यं। तेन येषां प्रसरे येषां निर्वृत्तिः या निर्वृत्तिः परमेश्वरस्य अनुभूयते तस्य औन्मुख्यम् इति। औन्मुख्यं विकासिता, औन्मुख्यं तदानीं स्पष्टतया प्रतिभाति। एवं चिन्तितव्यं यत् परमेश्वरः ज्ञानेच्छा क्रिया इति प्रसरात् पूर्वं कीदृशः आसीत्, पश्चाच्च कीदृशः भवति। तो एषु व्यावर्तितेषु सत्सु ईश्वरः यादृशः भवति, परमेश्वरः सदैव तादृशः भवति। परमेश्वरे स्थौल्यम् अर्थात् विकृतिः न भवति। अनन्तरं हि तत्कार्ये ज्ञानदर्शनशक्तिता। अनन्तरम् अपि पूर्वमेव मीमांसितं ज्ञानशक्तिस्तदर्थं हि योऽसौ स्थूलः समुद्यमः सा क्रियाशक्तिरुदिता ततः सर्वं जगत् स्थितम्। ज्ञानशक्तिः तदर्थं हि योऽसौ स्थूलः समुद्यमः सा क्रियाशक्तिरुक्ता ततः सर्वं जगत् स्थितम्। अनन्तरं हि तत्कार्ये ज्ञानदर्शनशक्तिता। उत्पत्तिकथायां तु इच्छायाः परोभागो यः या तस्मिन्नपि तत्कर्मनिष्ठा निवृत्तिप्राप्तिः तदौन्मुख्यं। कर्मावच्छिन्ना निवृत्ति औन्मुख्यम्। अनवच्छिन्ना निवृत्तिः सा निवृत्तिमात्रम् आनन्दशक्तिरिति यावत् तदौन्मुख्यं विकासिता चिदास्था प्रविकास इत्युक्तम्। अनन्तरं हि ये अत्र स्पष्टं न वा? किञ्चित् अयं श्लोकः ज्ञानशक्तिः तदर्थं हि इति श्लोकः किञ्चित् उत्पत्तिकथायां तु इच्छायाः पूर्वभागे यत् पुरा अस्माभिः प्रोक्तं यत् तस्य पौर्वापर्यं कल्पनीयं। पुरा भवति ज्ञानशक्तिः, इच्छाशक्तिः। तस्मिन् कर्मणि कर्मनिष्ठा निवृत्तिः प्राप्तिः तदौन्मुख्यम्। कर्मावच्छिन्ना निवृत्तिः औन्मुख्यम्। अनवच्छिन्ना निवृत्तिः निवृत्तिमात्रम् आनन्दशक्तिः आनन्दशक्तिम् इति निवृत्तिमात्रम् आनन्दशक्तिरिति यावत् तदोन्मुख्य निवृत्तिः स्पष्टं। निवृत्तिः नाम वैद्याभावः, चिदात्मना अवस्थानं। वेद्याभावेऽपि चिदात्मना अवस्थानं, पूर्णतया अवस्थानं निर्वृत्तिर्भवति। तो अस्य औन्मुख्यं औन्मुख्यं भवति इच्छाशक्तेः पूर्वं कर्मावच्छिन्ना निवृत्तिः औन्मुख्यं भवति और अनवच्छिन्ना निवृत्ति मात्रम् आनन्दशक्तिः भवति। तदौन्मुख्यं विकासिता चिदास्था प्रविकास इत्युक्तं। तस्य ईदृशम् औन्मुख्यं चिदास्था प्रविकासः, चिदि या अवस्थानं तादृशः प्रविकासः प्रविकास इति पदेन निर्दिश्यते। अनन्तरं हि तत्कार्ये ज्ञानदर्शनशक्तिता। ज्ञानशक्तिस्तदर्थं हि योऽसौ स्थूलः समुद्यमः। तदनन्तरं
परस्तस्मिन् विलक्षणे कार्ये यद् ज्ञानं तत् प्रकाशमानशक्तिरूपता चिदात्मना सर्वप्रतिपत्तुः सर्वप्रतिपत्तृणामेव मेव प्रतिपत्तृणां अवेद्यम् अंतःकरणैव प्रकाशमानम्। प्रतिपत्तॄणाम् अवेद्यम् अंतःकरण प्रतिपत्तॄणां सर्वप्रतिपत्तॄणां प्रतिपत्तॄणाम् अवेद्यम् अंतःकरण इव प्रकाशमानं तत्कार्यं ततः सा ज्ञानशक्तिः। परतः तस्मिन् विलक्षणे एक पूरा द्विविधा निवृत्ति प्रोक्तम। एक तो आनंद आनंद इति प्रोक्तम, आनंद इति प्रोक्तम निर्वृत्ति मात्रम आनंद शक्ति रीति यावत् अनवच्छिन्ना निर्वृत्ति मात्रम आनंदम और कर्मावच्छिन्ना निवृत्ति औन्मुख्यम। औन्मुख्यम आनंदम परतः तस्मिन् विलक्षणे कार्ये यद् ज्ञानं भवति तत्प्रकाशन शक्ति रूपता चिदात्मनः सर्वप्रतिपत्तॄणाम् अवेद्यम् अंतःकरण इव प्रकाशमानं तत्कार्यं यतः सा ज्ञानशक्तिः। सा ज्ञानशक्तिः कर्म इच्छा इत्यस्मात् कथं भवति तत् अत्र चिदात्मनः प्रतिपत्तॄणां सर्व अंतःकरण अनवच्छिन्नम् इति यावत् अंतःकरणम् अनविच्छिन्नतया वर्तमानः और अनन्तःकरणम् इव कारेण, यतो हि एभ्यः अंतःकरण इव प्रकाशमानम् अंतःकरणम् इव न प्रकाशते, अतएव तत् प्रकाशमानम् इव तत्कार्यं यतः सा ज्ञानशक्तिः भवति। अनन्तरं सर्वप्रमात्र वेद्य स्थूल कार्याकार संपत्तिफलः समुद्यम इच्छा विषय एव क्रियाशक्ति। तदनन्तरं ज्ञानशक्तिरनन्तरं सर्वप्रमात्र यावत्तु अंतःकरणे प्रपत्तॄणाम् अवेद्यम् अंतःकरण इव प्रकाशमानम् अंतःकरणं यावत् अंतःकरणस्य प्रकाशकत्वेन इव वर्तमाना तावत् सा ज्ञानशक्ति इति पदे निर्दिश्यते। तदनन्तरं सर्वप्रमात्र वेद्य स्थूल कार्याकारः सर्वप्रमात्रीणां यदानीम् अंतःकरण अवच्छिन्नत्वेन यदानीं कार्याकार संपत्तिफलः उद्यमः इच्छा विषय एव तदानीं सा क्रियाशक्ति इति पदेन निर्दिश्यते। समुद्यमः समुद्यम इच्छा विषय संप्रतिपत्तिफलः समुद्यमः इच्छा विषयः समुद्यम एव इच्छाया विषयः सा एव इच्छा विषय एव क्रियाशक्तिर्भवति। ततएव परिसमाप्तिः व्यवहार्य कार्यलाभात् इत्युक्तं ततः सर्वं जगत् स्थितम्। ततएव तस्मात् व्यवहार्य कार्यलाभात् इति उक्तं ततः सर्वं जगत् स्थितिः। जगतः स्थितिः तदनन्तरं ज्ञानेच्छा क्रियायाः प्रसरानन्तरं भवति। न केवलं जगत् निर्माणम् एवं यावद् एकैक घटकरणकालेपि एवं शक्तिरूपता इत्याह। केवलं जगत् निर्माणे सति जगत् निर्माण एव तन्न भवति क्रियास्थितिः व्यवहारिकस्थितिरेव केवलं न भवति, किन्तु एकैक घटकरणकालेपि एवं शक्तिरूपता इत्याह। यदानीं घटं निर्मीयते नाम ये घटादि मृद उपमर्दनकालेपि घटैककरणं यत् अस्माभिः वेदान्तशास्त्रे घटं मृत्तिकाया उपमर्दनं यावत् भवति तावत् कालेपि एवं शक्तिरूपता अस्य परमेश्वरस्य भवत्येव। एवं सर्वम् उत्पत्तिकाले शक्तित्रयात्मका न निवृत्ता न चौन्मुख्यं निवृत्तं नापि निवृत्तिः। एवं सर्वम् उत्पत्तिकाले सर्वघटाधिकरणकाले इच्छा ज्ञान क्रियात्मका तावत् सिद्धं भवति। औन्मुख्यम इच्छा पूर्वभागो अस्ति कर्मावच्छिन्न विशिष्ट निवृत्ति पूर्वं मोक्तम् औन्मुख्यम इच्छा कर्म इच्छा पूर्वभाग औन्मुख्यम इति पदेन निर्दिश्यते। कर्मावच्छिन्न विशिष्ट निवृत्ति रूपः औन्मुख्यम नाम कर्मावच्छिन्न कर्मस्तु अत्र यथा दृष्टान्ते घटाधिकरण कालम और सृष्टि रूपता सृष्टादि निर्माण काले औन्मुख्यम इच्छायाः पूर्वभागः औन्मुख्यम भवति। तो इच्छा कर्मावच्छिन्न विशिष्ट निवृत्ति रूपः औन्मुख्यम
अन्यापि अनवच्छिन्नानन्दरूपा निर्वृत्तिर् अनिवृत्ता अनिवृत्ता। अनिवृत्ताः तदभावे विशेष निर्वृत्तेः अभावात् यथा बोधाभावे विशिष्ट घटादि बोधस्य तद्घटस्तद्घटः इत्यादि रूपेण या बोधा भवति विशिष्ट घटस्य तदैव अन्यापि अनवच्छिन्नानंद रूपा पूरा प्रोक्तम यत् अवच्छिन्नानंद रूपा भवति भवति अनवच्छिन्नानन्दरूपा। अनुमुख्यम और अनवच्छिन्न आनंद रूपा भवति निर्वृत्ति। तो अपि अन्यापि अनवच्छिन्न आनंद रूपा निर्वृत्ति अनिवृत्ता निर्वृत्ति तादृशी निर्वृत्ति आनंद रूपा निर्वृत्ति अपि वरीवर्ति सा च निर्वृत्तिः तत्र भवत्येव विशेष निवृत्तेरभावात् यदि सा आनंद रूपा अनवच्छिन्न आनंद रूपा निर्वृत्ति न स्यात् तस्याभावे विशेष निवृत्तेरभावात् बोधाभावे बोधः न भविष्यति विशिष्ट सामान्याभावे विशेषाभाववत् विशिष्ट घटादिबोधः बोधस्य बोधाभावः भविष्यति अतएव निवृत्तेर विशिष्ट रूपता प्राप्तिरिति प्राप्तिग्रहणं पूर्वं कृतम्। सम्यक्। यथा बोध सामान्याभावे विशिष्ट बोधो न स्यात् तद्वत् अत्र आनन्द सामान्याभावे विशेष निवृत्तेः अभावः वक्तव्यः। अभावः स्यात् एवं सति अतएव अनवच्छिन्नानंद रूपा निवृत्तिः भवत्येव निवृत्तिः सदैव तिष्ठति अतएव निवृत्तेर विशिष्ट रूपता प्राप्तिः इति प्राप्तिग्रहणं पूर्वं कृतं। यदि वा निवृत्ति शब्देन पूर्ण शक्ति रूपात्ता शक्ति पंचकाय यदि वा शब्द रूपेण निवृत्ति रूप शब्देन पुरा यद निवृत्ति परिभाषितं तेन वेद्यादि अभावः वेद्याभावः अर्थात पूर्णता अत्र अर्थान्तरम् उह्यते। निवृत्तेर यदि वा निवृत्ति शब्देन पूर्ण शक्तिः उपात्ता शक्ति पंचकाय पूर्ण चित्शक्तिः उपात्ता चित् शक्ति उपात्ता आदौ चित् शक्तिः ज्ञानेच्छा क्रिया चित्परादि इति शक्ति पंचकम् अस्य मूलम् एभ्यः चित् शक्तिरेव तावत् उपात्ता शक्ति पंचकाय शक्ति पंचक रूपेण प्रसराय अस्य पूर्ण शक्तिरेव निवृत्तिपदेन निर्दिश्यते इति अर्थान्तरूपः। एक शक्त्यभावेपि कार्योत्पत्तिर्न स्यात् इत्याह। यदि एक चित्शक्ति मात्रं स्यात् तर्हि अपि कार्योत्पत्ति न भविष्यति न सिद्ध्यति। यदेक तरनिर्याणे कार्यं न जायते तस्मात् सर्वपदार्थानां सामरस्यम् अवस्थितम्। अतएव सर्वासां एकतर निर्याणे यद एकतर निर्याणे कार्यं जातु न जायते यदि एकया एव शक्त्या कार्यं न सिद्ध्यति कार्यं जातु न जायते तस्मात् सर्वपदार्थानां सामरस्यम् अवस्थितं। सर्व अग्रे अस्य क्रियाणे अपगतौ एकतर शक्तेः अपगतौ कार्यं पंचसु एका इति वा अर्थः भविष्यति। पंचसु यदि एकापि शक्तिः न भवति तर्हि कार्यसिद्धिर्न भविष्यति। तस्मात् सर्वपदार्थानां सामरस्यम् अवस्थितम्। सर्वपदार्थानां तु पत्तो शक्तिमदात्मकं स्थितम् एव एकया एव। यथा ज्ञाने च उत्पत्ति स्थिति लय तिरोधान संहारादौ पृथक पृथक शक्तयः न भवन्ति सर्वेषाम् एव शक्तीनां सामरस्यं सर्वत्र युज्यते इत्यस्य अभिप्रायः। तस्माद् एकतरस्य शक्तिभेदस्य निर्याणे अपाये कार्यं न कदाचित् स्यात् इत्युक्तः। तस्मात् सर्वपदार्थानाम् उत्पत्तिकाले सर्वतत्त्वमय शिवतत्त्वोपयोग इति न कदाचनापि शिवस्वरूप संस्पर्श विरहिता महासर्ग प्रारंभ इति भावानाम् एकैकस्य निर्वाणेऽपि परमेश्वरस्य स्पर्शरसो अखण्डित एव इति सामरस्यं परिभाष्यते। ये परमेश्वर स्पर्श रसः अखण्डितमेव सर्वासु शक्तिषु स्वे स्वे व्यापारेषु प्रवृत्तासु अपि परमेश्वरस्य स्पर्शः भवत्येव इत्येवस्य सामरस्यम्। कुम्भकारस्य उदाहरणं दीयते। कुम्भकारस्यापि घटकरणे सर्वशक्तिशिवात्मता तदपरिज्ञानात् तु कुम्भकारता इत्यर्थः। यदानीं कुम्भकारः घटं निर्माति तेन तस्य घटेन सर्वशक्तिशिवात्मका घटकरणे सर्वशक्तिशिवात्मका यदि जानाति घटादिकं
घटपरिज्ञानात् तु तद् अपरिज्ञानात् कुम्भकारता। यदानीं घटं वस्तुतः घटं करोति तावत् यदानीं कुम्भकारः घटं यदानीं न निर्माति तदानीमपि कुम्भकार इति पदेन संज्ञया निर्दिश्यते। किन्तु एवं यदानीं घटकरणं यदानीं घटं निर्माति तदानीं सर्वशक्तिशिवात्मता तस्य कुम्भकारस्य प्रसिद्धम्। सम्यक् एकत्र सम्यक्। इति तरप्पाठः औन्मुख्यनिवृत्ति द्वित्वापेक्षया। अच्छा अच्छा, औन्मुख्य निर्वृत्ति इत्यनयोर्मध्ये एकतरमपि न स्यात् यदि। एकतरमपि न स्यात् इति तरप्तमपा तरप्तमपा तरप्पाठः एकतरः इति तरप्पाठेन औन्मुख्यनिवृत्तिद्वितया अपेक्षा। औन्मुख्यं निवृत्तिर्वा अन्यतः न केवलं घटाधिकरणकाले सर्वशक्तिसम्भवः यावत् ग्रहणकालेऽपि इत्यर्थः। केवलं घटाधिकरणकाले सर्वशक्तिसम्भवः न भवति, किन्तु ग्रहणकालेऽपि यदानीं घटस्य ग्रहणं भवति प्रतीतिर्भवति तदानीम् अपि अस्य सर्वशक्तिसम्भवः नाम सर्वासामेव शक्तीनां तदानीं समरसता सामरस्यं भवति इति अग्रे विशदायते। घटाधिग्रहणकालेऽपि घटं जानाति सा क्रिया जानाति ज्ञानमत्रैव निरिच्छोर्वेदनक्षतिः। घटस्य ग्रहणकालेऽपि घटं जानाति सा क्रिया जानाति क्रियायाः ज्ञानम् अत्रैव निरिच्छोर्वेदनक्षति। यदि ये सर्वासां ज्ञानेच्छा क्रियाणां घटग्रहणकाले सर्वासां सामरस्यं कथं भवति अत्र विशदायते। इदानीं घटं जानाति तो घटं जानाति क्रिया सा क्रिया जानाति ज्ञानम् अत्रैव निरिच्छो। यदि न जानाति तर्हि तस्य ज्ञानं न स्मृति। एकस्यापि अपाये एकस्यापि शक्त्या अभावे कार्यसिद्धिर्न भविष्यति। औन्मुख्याभावस्तस्य निवृत्तिर्निवृत्तिं विना द्वेष्ये प्रवर्तते नैव न च वेत्ति विनाचितम्। घटादिज्ञान औन्मुख्याभावास्त यदि वेदनक्षतिः ज्ञानं न भविष्यति तर्हि औन्मुख्यं न भविष्यति। औन्मुख्याभावे निवृत्तिं विना निवृत्तिं विना औन्मुख्यम् अपि न भविष्यति निवृत्तिः अपि न भविष्यति। द्वेषे प्रवर्तते नैव और तस्य न च वेत्ति विनाचितम्। द्वेषे प्रवर्तते चैव किञ्चित् उपरि क्रियताम्। द्वेष्ये प्रवर्तते मुख्याभावतः हाँ तत्कर्म निवृत्ति विना द्वेष्ये प्रवर्तते न च चित्तम अभेद प्रत्यमर्श शक्ति विना पूर्णबोधात्मना कर्ता। और येषां निवृत्तिः वेद्यत्वे असति वेतृत्वे असति औन्मुख्यम् अपि न भविष्यति निवृत्तिरपि न भविष्यति। तो नहीं औन्मुख्य रूपां तत्कर्म निवृत्ति विना द्वेष्ये प्रवर्तते न च चित्तम द्वेष्ये न च चित्तम अभेद प्रत्यवमर्श शक्ति विना औन्मुख्य रूपां तत्कर्म निवृत्तिं विना द्वेष्ये प्रवर्तते न च चित्तम अभेद प्रत्यवमर्श शक्ति विना पूर्ण शुद्ध द्वेष्यः अत्र स्पष्टं नास्ति किञ्चित् अवलोक्य वदामि। एकवारं व्याख्यां पठामि वा सम्पूर्णं? हाँ पठ्यताम्। घटादिज्ञानकाले यत् घटं जानाति चिदभेदाख्य अतिवैचित्र्य भिन्न घट देवदत्तात्मक वेद्य वेदक आभासनं नाम यत् क्रमिकम् अपूर्वं रूपं सा ज्ञानलक्षणा क्रिया पूर्वापरीभूत अवयवा न तु जानामीति वचनप्रवृत्तिकाल एव। जानातिरूपत्वात् ज्ञानम् अत्रैव क्रियात्मनि स्थितम्। निरिच्छोः अवधानरहितस्य वेदनं न भवेत्। मनसा अनधिष्ठानात् अवधानवद्दर्शनमेव इच्छा
तत्र च इच्छा क्रिया पूर्वभागः औन्मुख्यम् तत्कर्म निर्वृत्तिः ओहो ओहो द्वेष्यकर्मसु यदि यदि तदौन्मुख्य औन्मुख्य रूपां तत्कर्म निवृत्तिं विना द्वेष्ये प्रवर्तते, द्वेष्ये अपि न प्रवर्तते, अर्थात द्वेष्ये कर्मसु प्रतिकूलेषु अपि कर्मसु प्रवृत्तिर्न भविष्यति इत्यस्य अर्थः। एवम् एतद्विना नास्ति जो द्वेष्ये यदि अस्य कैमुतिकन्यायः अपि यत् सम्यक् गच्छति, सम्यक् घटति, यदि द्वेष्येऽपि निवृत्तेरभावात् औन्मुख्याभावात् कस्मिंश्चित् कर्मणि प्रवृत्तिः न सिद्ध्यति। द्वेष्ये अपि इति वाक्यशेषे कृते सति अपि शोभनं प्रतीयते। विनाचितं द्वेष्ये अपि न प्रवर्तते, अपि न प्रवृत्ति। यद्वा द्वेष्ये प्रवृत्ति न स्यात्, यदि राग प्राप्ते प्रवृत्ति वरम स्यात्, किंतु द्वेष्ये अपि प्रवृत्ति न सिद्ध्यति। प्रतिकूले भी प्रवृत्ति तत्कर्म निवृत्तिं विना द्वेष्ये न हि औन्मुख्य रूपां तत्कर्म निवृत्तिं विना द्वेष्ये प्रवर्तते। न च चित्त प्रभेद प्रत्यवमर्श शक्ति रूपां विना पूर्ण शुद्ध बोधात्मा कर्ता वा इति कर्ता वेत्ति घटादीन संविनिष्ठत्वात् विषय व्यवस्थितीनां संविनिष्ठत्वात् विषय व्यवस्थितीनां सर्वापि व्यवस्थितयः स्थितयः संविनिष्ठा भवन्ति। अतएव यथा वेदान्ते दृष्टिसृष्टिवादः अत्र किञ्चित् आनुरूप्यं वर्तते। शक्तिभेदस्य निर्याणे अपाये अस्य आशयः ईदृशः यदि शक्तिभेदे शक्तिषु अपायः एकस्यापि अपायः पार्थक्यं स्यात् तर्हि कार्यं न सिद्ध्यति इत्येव एतावता साधितम्। सैव चित्शक्तिः सामान्या निर्वृत्तिशक्तिः आनन्दरूपा। ज्ञानकाले शिवत्वाभावम् आशङ्कमान आह सैव चित्शक्तिः। ये स्पष्टं जातं न वा? जातं सर्वेषां शक्तीनां सामरस्यम् एतावता साधितं यत् एकायाः अपि शक्तेरभावात् कार्यसिद्धिर्न भविष्यति। और ये संबिन्निष्ठ औन्मुख्ये असति निर्वृत्तिर्न भविष्यति, निवृत्तेरभावात् द्वेष्ये भी प्रवृत्तिः न भविष्यति। द्वेष्ये यदि अपि इत्यनेन अस्य संगतिः सुष्ठु लगति। दैव चित्शक्तिः सामान्य निर्वृत्तिः शक्ति निवृत्तिशक्तिरानन्दरूपा। सा चित्शक्तिः सामान्य निर्वृत्तिः आनन्दरूपा इति भवति। ज्ञानकाले शिवत्वाभावम् आशङ्कमाना आह। किन्तु ज्ञानकाले पुरा प्रोक्तं यत् शिवस्य स्थौल्यं सदैव वर्तते। सर्वासु प्रसरदशायां शिवस्य स्थौल्यं न भवति। शिवः यथावत् भवति। तत्र ज्ञानकाले कदाचित् यदानीं प्रतीतिर्ज्ञानं भवति, बोधः भवति, तदानीं शिवत्वम् आच्छाद्यते न वा इति वीप्सायाम् अग्रे अस्य विवेचनं क्रियते। बुद्धिं विना कथं बोधः सा बुद्धिः प्रकृतेः प्रजा न च तस्य तया योगः इति चेदपरस्थितौ। सा बुद्धिर्यत् पुनः सूक्ष्मं सर्वदिक्कं व्यवस्थितं ज्ञानं बोधमयं तस्य शिवस्य सहजं सदा। बुद्धिं विना बोधः न भवति। बुद्धिः प्रकृतेः प्रजा, प्रकृत्या बुद्धिः जायते। न च तस्य तया योगः, तस्य परमेश्वरस्य बुद्धेः न च तस्य तया योगः, तया प्रकृत्या योगः इति चेत् अपरस्थितौ। सा बुद्धिः पुनः सूक्ष्मं सर्वदिक्कं व्यवस्थितं। तो सा बुद्धिः सर्वदिक्कं सर्वदिक्षु सूक्ष्मा बुद्धिः व्यवस्थिता भवति। ज्ञानं बोधमयं तस्य शिवस्य सहजं सदा। शिवस्य
बुद्ध्यादि अवच्छिन्नस्य अपि शिवस्य तस्य बुद्ध्यादि प्रकाशकत्वेन शिवस्य सहजं बोधः भवति। अतएव ज्ञानकाले यदानीं घटादि प्रतीतिकाले शिवस्य शिवत्वाभावः न भवति एषां मते। सम्यक्। अस्माकं मते यद् बुद्धिः परप्रकाश्यः वर्तते किं मया दक्षिणामूर्तिस्तोत्रे आगच्छति घटः परप्रकाश्यत्वं तत् नानाच्छिद्रघटोदरस्थितमः दीपप्रभावासि ज्ञानं करणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभाति एतत् समस्तं जगत्। अग्रे अन्यत्र वर्तते देहं प्राणमपि इन्द्रियाणि विचलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमामिति भ्रान्ता भ्रमवादिनः। अत्र मायाशक्तिविलासकल्पित महाव्यामोह संहारिणे सा बुद्धिः सूक्ष्मतरा, सा बुद्धिः पुनः सूक्ष्मं सर्वदिक्कं व्यवस्थं बुद्धिः सर्वव्यापकत्वं यत्किञ्चित् बुद्ध्या प्राप्यते तत्र तत्र बुद्धिः व्याप्नोति। ज्ञानं बोधमयं तस्य शिवस्य सहजं सदा सहजं ज्ञानमयं बोधः बुद्धेः अपि वर्तते। अतएव शिवत्वाभावः ज्ञानकाले न भवति। न्यायादिभिर्न तुल्यत्वं तैर्हि या प्राकृतिमतिः तस्या एव आत्मधर्मत्वम् इष्टं न परबोधके। अत्र न्यायादिभिर्न तुल्यत्वं तैर्हि या प्राकृतिमतिः तत् न्यायादिदर्शने बुद्धिश्च प्रकृतेः प्रजाता जड़ा न च तया तस्य सर्वशक्तेः शिवत्वस्य निर्मलत्वस्य सम्बन्धः इत्येवं चेत् तन्न न्यायादिभिः अति न्यायमतम् अत्र असत्कृतं मनेन न्यायादिभिः ज्ञानं बोधो बुद्धिवृत्ति कथं वृत्तिमतीं बुद्धिं विना स्यात्। जानातीति ज्ञानं बोधो बुद्धिवृत्ति कथं वृत्तिमतीं बुद्धिं विना स्यात्। बुद्धिश्च प्रकृति प्रजाता जड़ा न च तया तस्य सर्वशक्तिः शिवतत्त्वस्य निर्मलस्य सम्बन्धः इत्येवं चेत् तन्न सर्वशक्तेः अपरावस्थायाम् अभेदाख्याता एकरसायां पुर्यष्टक प्रमात्रीणां सा बुद्धिः तत्पुनः पूर्णतायाम् एक तो अपरावस्थायां बुद्धिः अस्माकं यत् अस्माकं मते भी बुद्धिः पुर्यष्टक प्रमात्रीणाम् एव एका बुद्धिः भवति। अच्छा। वेदांते भी अविद्या काम कर्म अंतःकरण चतुष्टय ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि पंचतन्मात्रा पंचमहाभूतानि इत्येव पुर्यष्टकं मन्यते सा बुद्धिः। शैवेषु आगमकेषु अपि चितिः चित्तं च चैत्यं च चितिः चित्तं च चैत्यं च चितिः चित्तं च चैत्यं च एवं कृत चैत्यम् इति चितिः चित्तं च चैत्यं च ये पुर्यष्टकं वल कला प्राण शरीरं च पुर्यष्टकम् उदाहृतम्। अत्रापि बुद्धिः अपरावस्थायाम् अभेद आख्याताओ एकरसायां पुर्यष्टक प्रमात्रीणां बुद्धिर्भवति अपरावस्थायां। पुनः पूर्णतायां परावस्थस्य अतएव सूक्ष्मम् अभिन्नं वेद्यतायाम् अनुपयातम् अतएव दिक्कालाखण्डितं ज्ञानं बोधमात्रम् अप्यबोधरूपं तत्सर्वं ज्ञानं सर्वदिक्कं यत्पूर्वं मूलकारिकायां वर्तते तस्य व्याख्यानम् इदानीं क्रियते। ये स्पष्टं जातं। सर्वदिक्कं बुद्धि नैयायिकमतं निरस्य बुद्धिः अपरकाले अपरावस्थायां बुद्धिः भवति पुर्यष्टक प्रमात्रीणां बुद्धिर्भवति अपरावस्थायां सूक्ष्मम् अभिन्नं वेद्यतायाम् अनुपयातं तत्र केवलं ज्ञप्तिमात्रं यद् भवति तस्यापि बुद्धि इति पदे निर्देशः कुर्वन्ति आगमिकाः।
बुद्धेः जडत्वं निराक्रियते इत्यर्थः खलु। इत्यर्थः। उभयोः अपरावस्थायामपि और सर्वावस्थायाम्। परावस्थायामपि। अतएव सर्वदिक्कं सर्वदिक्काल अखण्डितं ज्ञानं बोधमात्रम् अबोध्य रूपं तस्य शिवस्य सहजं सदा अबोधरूपं तत् तस्य शिवस्य सहजं सदा सहजं भवति। तस्या एवं प्राकृतबुद्ध्युल्लासेऽपि तत्सद्भावात् एष तद्विना। एव हि विज्ञेयो न्यायः इच्छां प्रति स्फुटं। यथा बुद्धेः बुद्धिं परिभाष्य एवमेव इच्छायामपि योजनीयम्। इच्छा अपि सर्वदिक् इच्छायाः अपि एवं एवमेव एव हि न्यायः। विज्ञेयो न्याय इच्छां प्रति स्फुटम्। न्यायादिभिर्न तुल्यत्वं तेरिया प्राकृतिमिति। प्राकृतिमतिः तस्या एवात्मधर्मत्वम् इष्टं न परबोधके। मतेः बुद्धिः एष एव हि विज्ञेयो। ये अस्य सारांशः न्यायः। अत्र कथ्यते। ननु जानाति ज्ञानं बोधो बुद्धिवृत्तिः कथं वृत्तिमतिं विना बुद्धिः स्यात् इति जातम्। एवमेव जातम्। हि बुद्धि ज्ञानविषये यत् इदानीम् एतावता मीमांसितं तत्सर्वम् इच्छायां प्रति अपि एवमेव ऊहनीयम्। एवम्। उपरि क्रियताम्। तदेवं प्रसृतो देवः कदाचित् शक्तिमातृकी सर्वतत्त्वमयता शिवतत्त्वावस्थानम् आह। न तु परमेश्वर स्वभावभूता परा या अन्यै मनः संकल्प रूपा न तु परमेश्वर स्वभावभूता परापरवस्थिता इति वादिनां मतम् अत्र। तदेवं प्रसृतो देवः कदाचित् शक्तिमातृके सर्वतत्त्वमयं तद एवं देवः कदाचित् शक्तिमातृके स्वविमर्श शक्त्यां प्रतिबिम्बः शक्तिमात्रे देवः एवं प्रसृतः अर्थात् षट्त्रिंशत् तत्त्वाकारतां परिणतः। षट्त्रिंशत् तत्त्वाकारतया सहजं न चास्य बाह्यकरणे सिद्ध्यन्ति सकला क्रियाः न हि स्मृति सुखेच्छादौ चक्षुरादीनि साधनं तेन इच्छा स्मृति सुख दुख वेदनानाम् आधारो न खलु मनोचेन्द्रियाणि देहेऽपि व्रजति न च तत्समाश्रयत्वं तेभ्यो अन्यं पुरुषम् अतः प्रकल्पयामः। पुरुषस्य भिन्नत्वम् अनेन साधितं यतो हि केवलं सकला क्रिया बाह्यकरणैः एव न सिद्ध्यति। स्मृति सुखेच्छादो चक्षुरादीनि बाह्यार्थ प्रतीतिः एव तत्र हेतुः कारणं न भवति। तेनैव देहोपि व्रजति न तत्समाश्रयत्वं तेभ्यो अन्यं पुरुषम् अतः कल्पयामः। अन्यं तेभ्यः विलक्षणं पुरुषं वयं कल्पयामः इति येषां मतम्। इच्छा द्वेष प्रयत्न सुख दुख ज्ञानानि आत्मनो लिंगम आत्मधर्माणि सन्ति न्यायसूत्र। न्यायवादिभिः। अच्छा, ये अग्रे मूलं पठ्यते। बिभर्तिरूपमिच्छातः रूपमिच्छातः कदाचित् ज्ञानशक्तितः सदाशिवत्वमुदरेकात् कदाचित् ऐश्वर्यं स्थितिं क्रियाशक्तिसमाभोगात् कदाचित् स्थूलवेदनात् विद्येशानत्वं मन्त्रमन्त्रेश्वरात्मताम्। इदानीम् इच्छादि संयोगेन ईश्वरः कं रूपम् आसादयति इति मीमांस्यते। इच्छातः कदाचित् ज्ञानशक्तितः ईश्वरः परमेश्वरः सदाशिवत्वमुद्रेकात् कदाचित् ऐश्वर्यं स्थितिम्। इच्छाशक्तेः उद्रेकात् ज्ञानशक्तेरुद्रेकात् सदाशिवः और इच्छाशक्तेरुद्रेकात् ईश्वरतां प्राप्नोति। क्रियाशक्ति समाभोगात् क्रियाशक्त्याः संयुक्तः स एव ईश्वरः। स्थूलवेदनात् विद्यात्वं शुद्ध विद्याभावं प्राप्नोति। विद्येशानं मंत्रेश्वर शुद्धाध्वे पंच सन्ति मंत्रेश्वरात्मं कला काला कला कला सकला भवन्ति प्रलया कलाः विज्ञाना कलाः और विज्ञाना कलाः मंत्रेश्वराः पंचधा भावं प्राप्नोति। ज्ञानेच्छा क्रिया इत्यादि संयोगेन स एव ईश्वरः सदाशिवत्वम् ईश्वरः
मंत्र मंत्रेश्वरः विद्येश्वरः मंत्र मंत्रेश्वरः इत्यादि पंचरूपं प्राप्नोति। आत्मप्रच्छादन क्रीडां कुरतो वा कथंचन माया रूपम इत्यादि खड्विंशत् तत्त्वरूपता। एवं ईश्वरः यथा पुरा प्रोक्तम् ईश्वरे स्थौल्यं न भवति, ईश्वर स्थूलतां न आपद्यते, स केवलं तद्वत् व्यवहरति। तो अस्य एक तिरोधान शक्ति भवति, तिरस्करिणी अस्माभिः तिरोधानकरीश्वरी भवति, तिरोधानकरी आत्मप्रच्छादन ईश्वरी क्रीडां भवति। सा तिरोधान शक्ति ही ईश्वरस्य आत्मस्वभावम् आच्छादयति। स्वभावाच्छादन पटुः इति केनचित् भक्तेन प्रोक्तं। स्वात्म प्रच्छादन पटुः आत्मा आत्मानं तिरोदधाति। तादृशं क्रीडां कुर्वतो वा कदाचन मायारूपम् इत्यादि षट्त्रिंशत् तत्त्वरूपतां प्राप्नोति इति वाक्यस्य। एतावता स स्वयमेव ईश्वरः पंचमंत्र मंत्रेश्वर विज्ञानाकल प्रलयाकला इत्यादि रूपेण स्वयं स्वात्मानं परिणमयति। तावत् ईश्वरत्वम् अस्य न प्रच्छाद्यते। ईश्वरत्वं यावत् तावत् तु भवति एव, शिवत्वं यावत् अत्र तु सर्वेभ्यः अधिगन्तुं शक्यते। इतः परं अग्रे प्रसृतः मायारूपं, मायां प्राप्त षट्त्रिंशत् तत्त्वरूपतां मायया आत्मप्रच्छादन क्रीडां कुर्वतो सा मायारूपं षट्त्रिंशत् तत्त्वाकारतां प्राप्नोति। बिभ्रद विभरति रूपाणि तावता व्यवहारतः यावत् स्थूलं जडाभास संघतं पार्थिवं घनम्। एवं कृत्वा उत्तरोत्तरं अंतःकरणादि रूपेण ज्ञानेन्द्रिय आदौ कंचुक रूपेण कंचुक रूपेण और ततः अग्रेपि किं किं भवति पंचकञ्चुकं श्रीचरण? पंचकं भवति नियति राग काल काल कला राग विद्या नियति इत्याकारेण अविद्या राग काल विद्या राग काल कला नियति नियति ततः अग्रे माया, ततः अग्रे अंतःकरणं मन बुद्धि अहंकार, ततः अग्रे ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि पंचतन्मात्रा पंचमहाभूतानि। एतावता सः आत्मप्रच्छादनं क्रीडां कुर्वतो मायारूपं षट्त्रिंशत् तत्त्वरूपतां प्राप्नोति। बिभ्रद विभरति रूपाणि तावता व्यवहारतः यावत् स्थूलजडाभासं पृथ्वी तत्त्वं यावत् भवति तावत् सः स्थूलजडाभासं बिभरति। जडशक्तिः अपि अस्य शक्तिरेव तावत्। तावदेव एवं मुक्तेन क्रमेण स्वरूपानुवृष्ट चिन्निवृत्तिरूप। तो अत्र यत् माया प्रच्छादनं भवति तत् माया प्रच्छादनेन ईश्वरस्य तत्र ईश्वरः स्वतः स्वदृष्ट्या न प्रच्छन्नः। तत्तत् तत्त्वेषु तादात्म्यापन्नेन एवं प्रतीयते यत् ईश्वरः इदानीं प्रच्छन्नः न प्रच्छन्नः। बिभ्रति विभरति रूपाणि तावता व्यवहारत यावत् स्थूलं जडाभासं संगतं पार्थिवं घनं। तावदेव मुक्तेन क्रमेण स्वरूपानुप्रविष्ट चिन्निवृत्तिरूप शक्तिद्वयः प्रकाशानन्दमयः पूर्णः परमेश्वरः शिवः प्रसृतः कदाचित् प्रथमतः शक्तिमात्र का औन्मुख्ये विषया अननुशक्ते निवृत्तिमये इच्छा पूर्व भागे परावरावस्थारंभ दशायां तदनुरूपं बिभर्ति ध्यायिनां ध्येयम्। बिभर्ति नाम रूपं धारयति, रूपं धारयति। माया इत्यनेन यथा कश्चित् शैलूषः नटः नानाविधं रूपं धारयति, एवं एक एव शिवः षट्त्रिंशत् तत्त्वेषु कमपि अन्यतमं रूपं धारयति। कदाचित् इच्छातः ज्ञानशक्ति इच्छाशक्ति रूपत्वात् निमित्तात् अथवा इच्छारूपमासादे तदनुरूपं पूर्वरूपं विभरति। कदाचित् पुनः ज्ञानशक्ति रूपत्वात् सदाशिव रूपं विभरति। देवस्यैष स्वभावोऽयं आत्मनः देवस्य स्वभावः यत् नाना तत्त्वाद्याकारेण स्फुरति तत्त्वावच्छिन्नः भूत्वा सः ध्यायिनां ध्येयः तत् कदाचित् उपासना
उपासना रूप कल्पना हत्रीणां भक्तानाम् उपकाराय अपि भवति। केचन स्थूलबुद्धयः मृत्पार्थिवादौ अभिषेकादि विधौ शिवतत्त्वम् उपलभन्ति, केचन स्वाभ्यन्तः करणे शिवत्वम् उपलभन्ति। अतएव शिवः मन्ये करुणया एव तत्तत् अधिकारभेदेन कस्य कस्मिन् योगिनः अंतःकरण चित्तैकाग्रतादि संपादनेन स्वाभ्यन्तरे ईश्वरं जानन्ति। शक्तिपातानुग्रहेण ये शाम्भवाः परशाम्भवा शक्तिपातानुग्रहेण केनाचित् उपायादि विना एव स्वयमेव एवमेव शिवाभास कस्यचित् भक्तिशालिना एवमेव किमपि अकुर्वत न ध्यायतो न जपतः यस्य एवमेव शिवाभासा भवति केषाञ्चित् तेषां कृते ये मंत्र मंत्र महेश्वर विद्येश्वर सकल प्रलयाकल विज्ञानाकल इत्यादि रूपेण ईश्वरः स्वात्मानं बिभर्ति, तादृशं रूपं बिभर्ति। तत् ईश्वरः स्वेच्छया एवं भवति। कदाचित् पुनः ऐश्वरीं तु स्थितिं कदाचित् क्रियाशक्तेः समाभोगात् पर्यन्त प्राप्त विस्तारात् विभर्ति, कदाचित् परापरावस्थान्तर भिन्ना अशेष वेद्य वेदक रूप बोधात्म प्रमात्र अवस्थया मंत्रादि रूपतां भवति। अत्र मंत्रादि रूपतां मंत्र महेश्वर इत्यादि रूपता ईश्वरः कथं बिभरति तत्र हेतुः उच्यते एकैकं कृत्वा। एकान्त भिन्नतैव वेद्यस्य विश्वस्य स्थूलत्वं प्रमातॄणां च बोधात्मत्वेपि शिवेच्छातो भेदापत्तेः स्थूलत्वम् अतो वेदनस्यापि स्थूलत्वम्। इदं तु वेद्य वेद विभागे यत् स्थौल्यं स्थूलता भवति, अन्ये चैनां विद्यां भेदोल्लासात् महामायाम् इच्छन्ति। यदि एका तो माया भवति प्रकृतिः और एक महामाया, ये विद्या एव महामाया विद्यां भेदोल्लासात् महामायाम् इच्छन्ति। केषाञ्चित् मते इमा विद्या एव विद्या तत्त्वं महामाया इति पदेन निर्दिश्यते। कदाचित् आत्मप्रच्छादनात्मका अभेदाख्याति संसार रूपां भ्रांतिं क्रीडामेव कथंचन तथा स्वभावत्वात् कुर्वतो मायाशक्तिः अपरावस्था बीजभूता रूपम् इति चोक्तानि तत्त्वानि आदिभूतानि येषां 37 तत्त्वानां तद्रूपतां सामान्येन बिभ्रत तद्विशेष रूपाण्यपि बिभर्ति तावता प्रसिद्ध व्यवहार निष्पत्तेः। ईश्वरस्य मायाशक्ति परावस्था बीजभूताः नानावस्थासु 37 तत्त्वात्मकत्वेन ईश्वरः कथं तत् 37 तत्त्वात्मकं रूपं कथं बिभर्ति तस्य हेतुम् उक्त्वा इदानीं तद्रूपतां सामान्येन बिभ्रत तद्विशेष रूपाण्यपि बिभर्ति तावता प्रसिद्ध व्यवहार निष्पत्ति। तत् प्रमात्र प्रमाण व्यवहारः ईश्वरेण एवमेव कल्प्यते। प्रसिद्ध व्यवहार निष्पत्तेः लोके भी सर्वत्र प्रमात्र प्रमेय व्यवहारः लोके यद्भवति तत्र 37 तत्त्वानां सामान्य रूपेण अपि और विशेष रूपेण अपि सैव ईश्वरः स्वात्मानम् आविष्करोति, रूपाणि तत् रूपाणि बिभर्ति इत्यस्य अभिप्रायः। अप्रसिद्ध व्यवहारान्तरं तु व्यवहारान्तरम् अस्तु ईश्वरस्य कार्याणाम् अनियमात् तदात्मकात् तेषामपि युक्तियुक्ता न बाधितुं शक्या। अप्रसिद्ध व्यवहारान्तरम् अपि ईश्वरस्य कार्याणाम् अनियमात् ईश्वरः कर्तुम् अकर्तुम् अन्यथा कर्तुम् ईश्वरः भवति। अतएव अप्रसिद्ध व्यवहारः अपि तदात्मतात् तेषामपि युक्तियुक्ता ईश्वरः तेषु अपि अप्रसिद्ध व्यवहारेषु अपि ईश्वरस्य अनुगतिर्भवति इति यावत्तु निर्विवादः तस्य केनापि बाधितुं न शक्यते। एतावता प्रतिजानीमहे। एतावता प्रसिद्ध व्यवहारेपि लोकव्यवहारेपि ईश्वरस्य एव तावत् ईश्वरे एव तत्तत् तत्त्वाक् आकारेण स्फुरति। अत्र अप्रसिद्ध व्यवहार मन्ये अनुग्रह इत्यादि विधौ ईश्वर एव स्वात्मा तत्तद्रूपं बिभर्ति इति एतावता मीमांसितं। 37 संख्या पूर्यते यावत् पार्थिवम् अग्रे यावत् पार्थिवं तत्त्वं तदनन्तरम् उपलभ्यते। अत्र यथा पार्थिवतत्त्वम् अत्र सर्व शिवादि धरण्यन्तं पृथ्व्यन्तं भवति। तत् पृथ्वी इत्यादि अग्रे
तत्त्वं न भवति। पृथ्वी इत्यस्मिन् सर्वेषां स्थूलानां स्थौल्यम् अत्र पर्यवसीयते। पृथ्वी इत्यस्य पृथ्वी तत्त्वात् तत्त्वं स्थूलत्वात् पर्यन्तवर्ति। पृथ्वी इत्यस्य स्थूलतरं किमपि न भवति, पृथ्वी एव स्थूलं भवति। अच्छा, एक द्वित्रिपलं यावत् एनं समाप्य पश्चात् अनेक सहकारी संपाद्य विशेषं कारणात् कार्यं स्थूलं भवति, व्यक्ततरत्वात् न तु सूक्ष्मं। महत्त्वेऽपि प्रधानादेः कारणस्य सौक्ष्म्यमेव, तथा चिन्मयत्वात् सर्वस्य यावत् प्रकाशान्वयः सत्त्वात् प्रभृति जलतत्त्वेऽपि शुक्लप्रकाशवर्णे तावत् कारणता संभाव्या, पार्थिवे तु यावत् तदस्ति चित् प्रकाशैक्या आख्याति मात्रात् पृथक प्रकाशात्मत्वेऽपि तदुक्तं जडाभासं कार्ष्ण्यात् एतावता पृथिव्याः पार्थिवेऽपि चित् प्रकाशैक्यं भवति एव। आख्याति मात्रात् पृथक प्रकाशात्मते अस्य कृते चित्शक्तिः चेतनारूपा जडशक्तिर्जडात्मिका। पृथक प्रकाशात्मक ललिता सहस्रनाम नामसु चित्शक्तिः चेतनारूपा जडशक्तिः जडात्मिका इत्यस्य परिशीलनम् अपेक्षते। इत्यस्मिन् तत्र अतीव प्राञ्जलतया तत्र निरूपितं परिवस्यारस्य कारेण। तदुक्तं जडाभासं कार्षणीयात् जडो अप्रकाश अभावो आभासो रूपम् अस्ति इति तत्। पृथिव्याः जडत्वे सति अपि चित्प्रकाशस्य तत्र कथं भवति? आख्याति मात्रात् चित्प्रकाशे पृथ्व्याम् अपि ईश्वरस्य परमेश्वरस्य नाम ज्ञप्ति मात्रत्वात् प्रतिभाति, जडतया प्रतिभाति। तस्य प्रतिभासनम् अपि चित्प्रकाश ऐक्य आख्याति मात्रात्, चित्रप्रकाश ऐक्येन पृथ्वी तत्त्वं बिभ्राणः परमेश्वरः प्रतिभाति। अतएव पृथक प्रकाशात्मत्वं, तस्यापि प्रकाशात्मकत्वं, पृथ्वी तत्त्वस्य अपि प्रकाशात्मकत्वं। जडाभासं कार्ष्ण्यात् आकाशादि भूतमय तन्मात्र पंचक व्यूहनात्मतया संगतम् अनन्तरं संपर्कान्तरा संभवात् अंत्यकार्यम् अतएव बहूनां संघातात् घनं स्वदेशान्तर प्रतिबंधकम् अत्यंत परसम्मिश्रणासहं परिपुष्ट द्वैत दृष्टि पर्यंत निर्विष्टम्। पृथिव्यां तावत् पर्यन्तम् ईश्वरस्य चित्प्रकाशैक्यं यावत् तावत् मन्तव्यम्। प्रसरदशायामपि अत ऊर्ध्वं यानि भुवनानि कार्याणि तानि येषामेव भूतानां विभवभूतानि अपरिसंख्यानि स एव निर्मिमीत इत्याह। अत ऊर्ध्वं ततः परं यदि 224 भुवनानि सन्ति, येषु भूतानि पंचमहाभूतानि एव निवृत्ति प्रतिष्ठा विद्या शांति शांत्यातीति पंचकलाः पंचमहाभूत संबंधिन्यः भवन्ति। भूमौ निवृत्तिः, जले प्रतिष्ठा, वह्नौ विद्या और शांति वायु तत्वे, आकाशे शांत्यातीत कला। येषु आसु पंचासु कलासु भुवनानि सन्ति। एकैकस्यां पृथ्वी तत्वे अष्टोत्तरशत भुवनानि भवन्ति। अप तत्वे 56 तत्वानि भुवनानि भवन्ति। वह्नि तत्वे 28 तत्वानि भवन्ति और वायु तत्वे 17 भुवनानि भवन्ति। आकाश तत्वे 16 भुवनानि भवन्ति। एवं विधाः भुवनानि यानि कार्याणि अत ऊर्ध्वं तानि येषामेव भूतानां विभवभूतानि, अर्थात पंचमहाभूतेभ्यः पृथक भुवनानि न सन्ति, भौतिकानि एव सन्ति। अपरिसंख्येयानि सैव निर्मिमीत इत्याह। तो भुवनानि सन्ति, एकैकस्मिन् भुवनानि तत्तद् भुवन संबंधिन्याः असंख्याकाः अपरिमिताः
अपरिमिताः तत्र विभवः। विभवाः सन्ति। तथा नाना शरीराणि भुवनानि तथा तथा विसृज्य रूपं गृह्णाति प्रोत्कृष्ट अधम मध्यमम्। ये अत्र शिव एव बिभर्ति, शिव एव येषां रूपेण स्फुरति इति यावत्तु सर्वत्र अनुगच्छति। तथा नाना शरीराणि भुवनानि तथा तथा विसृज्य विसृज्य निर्माय तत्तत् रूपं गृह्णाति। यदि ईश्वरस्य भगवतः ये नाना नानाकारतां कथं भवति इति अस्मिन् मीमांसितम्। समयः वर्तते, विरमामः वा? ये सम्पूर्ण यथा अन्येषां किञ्चिदेव अवशिष्टम्, रामसला इति किञ्चिदेव अवशिष्टम्। हा, 4-5 श्लोकाः, तत्र केवलं श्लोकानां आशयमात्रं भविष्यति। एवं शिवः स्वयमेव खण्त्रिष्यत् धरण्यादि कालाग्न्यादि शिवान्तानां भुवनानां यत् अस्माभिः प्रतिदिनं येषां शान्तिः प्रार्थ्यते, कालाग्न्यादि शिवान्तानां भुवनानां तेषु भुवनेषु ये ये यत् भुवन संबंधी या काचन सन्ति देवादयः, मनुष्यादयः, पिशाचादयः, शिवस्य व्याप्तिः सर्वत्र। तस्मात् सर्वासु अवस्थासु, तस्मात् शब्दार्थ चिंतासु न सा अवस्था न या शिवा। स्पंदकारिकायां लिखितं शब्दसु अर्थसु चिंतासु। शब्देन यत्किमपि निरूप्यते, अर्थेन यत्किमपि भाव्यते, मनसा बुद्ध्या वा यत्किमपि विचार्यते, तासु या काचित् अपि अवस्था भवति, तासु अवस्थासु कापि ईदृशी अवस्था नास्ति यत्र शिवः नास्ति। याम अवस्थां शिवः स्वस्मिन् न बिभर्ति। स्वयं यद्यत् तत्तत् आकारतया शिवः सर्वासु अवस्थासु वर्तमानः इत्यस्य अभिप्रायः। तो प्रोकृष्ट उत्तमाः देवादयः, मध्यमा मनुष्यादयः, अधमाः पिशाचादयः एवं यथा विश्व प्रपंच तननक्षमं तत्त्वरूपं खड्त्रिंशत्संख्यं कार्यं रूपेण विवर्ति, तदेव तस्य अन्तिम पंचभूतात्मकं पंचभूतानां यत् कार्याणि भुवनानि सन्ति तेषु भुवनेषु तत्तद् भुवन संबंधी व्यक्तिषु अपि ईश्वरः अनुगतः। ईश्वरः तत्तदाकारेण ईश्वर एव विभर्ति इत्यस्य। प्रथमे यत् विघ्न प्रत्युवादि प्रशमनार्थं यत् स्वात्मनात्म निवारणे कृतं, तो अत्रैव तस्य यत् सर्वं शिवमयम् इति अवलोकनीयं। शिवस्य सर्वात्मकत्वे सति विघ्नानां विघ्नकर्तॄणामपि पार्थक्येन कश्चित् प्रयोजनं तेषां पृथक्तया स्तुत्यादि प्रयोजनं नावशिष्यते। शरीर भुवन वासनाः अन्योन्यानुरूपाः गृह्णाति। तावत् हि ज्ञेयं रूपेण प्रतिभाविते क्रीडया दुःखवेद्यानि कर्मकार्याणि तत्फलैः संभत्स्यमानम् अपि तथा नरकारणवगह्वरे निवसानीति शरीराणि गृह्णाति परमेश्वरः। अब ये परमेश्वर से लीला कथा एका स्वामी आसीत्। अच्छा। एवं कुर्वता अस्माकं वयं निरयं यास्यामः। स कथयति निरयः मया नावलोकितं, तत्र गत्वा अवलोकयिष्यामि निरयः कीदृशः। शिवः ये नरके और नरके ये नारकिणः भवन्ति जनाः, तेषां रूपेण अपि शिव एव स्फुरति इत्येव। तेषां शिवस्य सर्वात्मकत्वं पृथक् भवति। तत्रापि ईश्वर केचन तात्विकाः विष्णुरेव जगदाकारेण परिणतः इति प्रतिज्ञापयन्ति। तद्वत् अत्रापि शिवः ज्ञाप्यते, किन्तु तत्र ते शिवस्य केवलं विष्णोः अनुगतिः केवलं शोभने पदार्थे मन्यते। यद् विष्णोः वर्णीयत्वात् यत्किमपि शोभनं यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश सम्भव इत्यादि रूपेण एव परिणामम् इच्छन्ति। किन्तु अत्र सर्वत्र प्रतिकूलेषु अपि
गर्हितेषु पुरा प्रोक्तं मत्र कुत्सितम् अकुत्सितं मत्र न भवति, गर्हितम् अगर्हितं न भवति। पाशुपति योग सूत्रे लिखितम् अमंगलम अपि मंगलम भवति, मंगलम अपि यत्र श्मशानेष्वा क्रीडा स्मरहर पिशाचा सहचरा चिताभस्मालेपः सृगप निकरोटी परिकरः, अमंगल्यम शीलम तव भवतु नाम एवं अखिलम तथापि स्मरदृणां वरद परमं मंगलम्। तो महोपकार्यां परितादिभिः परिवीताः और श्मशान भस्मादिभिः दिग्धांगाः अतीव अमंगलाः, अमंगलम अमंगलम वेशम परिधार्य अपि स्मरतॄणां भवान् परममंगलमसि, यतो हि भगवान् भवान् शिवः आसु अत्यंत कालाग्निरुद्रः सर्व किं करोति, कालाग्निरुद्रः सर्वं भस्मसात् करोति। तो कालाग्निरुद्रावस्थायाम् अपि भगवान् रुद्रः शिव एव परम कल्याणकारी एव इत्यस्य अभिप्रायः। शरीर भुवन वासना अन्योन्यानुरूपा गृह्णाति, तत्तत् आकारेण भगवान् शिवः तत्तत् आकारं गृह्णाति। स्थानानुरूपतो देहान् देहाकारेण भावना आददत् तेन तेनैव रूपेण प्रविभाव्यते। यथा ये कथ्यते देशभाषायां रामायणे गोस्वामी तुलसीदास महाभागः लिखति, जस कहौ सुनहु जस प्राकृत राजा, जस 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 काछिय जस चाहि जस नाचिय तस चाहिए काछा। तत्तत् वेशानुरूपम् एव व्यवहारानुरूपं तस्य वेशः भवति। जस नाचिय तस चाहिए काछा, तत्तत् वेशेन उत्तम मध्यम और गर्हितेषु शिव एव तत्तत् आकारेण देहान् देहाकारेण भावनाः आददत् भावनां आयच्छति, तेनैव रूपेण प्रतिभाव्यते। अग्रे क्रीडायाः दुःखवेद्यानि कर्मकारीणि तत्फले तर्हि शिवस्य कर्तृत्व भोक्तृत्वम् अपि भविष्यति। स्वस्वरूप ख्यातेर नरकादवपि स एव अस्ति इत्याह। क्रीडया दुःखवेद्यानि कर्मकारीणि तत्फलैः संभत्स्यमानानि तथा नरकार्णवगह्वरे निवासीनि शरीराणि गृह्णाति परमेश्वरः, तैव परमेश्वरः तत्रापि वर्तमानः। तस्मात् शब्दसु अर्थसु चिन्तासु नरकादिषु यत्किमपि मनसि संभाव्यते तत् सर्वं परमेश्वर एव। अग्रे क्रियताम्। यथा नृपः सार्वभौम प्रभावामोदभक्तितः क्रीडान् करोति पादात् पादात् पाद तद्धर्म धर्मतः क्रीडान् करोति पादातः पादाति संबंधी पादाति मुद्रणे त्रुटिः वर्तते। क्रीडन करोति पादाति धर्मास् तद्धर्म धर्मतः। राजानां पुरा इदानीं राजानां आसन् संबंधी चेष्टितानि पदाति संबंधी चेष्टितानि क्रीडन करोति पादाति इति पादाति इति पादाति धर्मान् इति पदं स्यात्। तो पादाति धर्मान् राजा पुनः वेशं परिधाय वेशं परिवर्त्य स कदाचित् पादाति भूत्वा पादाति सैनिकेषु तिष्ठति, कदाचित् अश्वारूढेषु तिष्ठति, कदाचित् अधिकारिषु जर्नल इत्यादिषु तत्तत् रूपं परिधार्य तत्तत् चेष्टां कुर्वाणाः राजानः पुरा भवन्ति स्म। तेषां निशाचर्या निशाटनादि कश्चित् भैरवशास्त्रेषु व्यापारः विद्यते, तस्य उल्लेखः संकेतः वर्तते। तथा प्रभुः प्रमोदात्मा किरडत्येवं तथा तथा तथैव प्रभुः भगवान् परमेश्वरः तत्तत् कालाग्न्यादि शिवान्तेषु भुवनेषु तत्तदाकारतां प्राप्तः स्पन्दः हर्षानुसारी। यतो हि यदि कर्मबन्धः ईश्वरेण भवति, स केनचित् कर्मणा प्रतिबद्धः तत्तत् योनिं नापन्नः, किन्तु परमेश्वरः तत् लीलया एव तां लीलां गृह्णाति। तिर्यक्षु अपि परमेश्वरस्य अनुगतिः। इत्थं शिवो बोधमयः स एव परनिर्वृतिः, सैव चोन्मुक्तां याति स्वेच्छाज्ञान क्रियात्मतां, सैव शाक्तशरीरादि नारकान्तां हि भूतता प्रसूयते स्वचिद्रूप प्रमुखं पार्थिवान्तकम्। इत्थम् इतरूपेण यथा अस्माभिः एतावता सर्वस्य शिवात्मकत्वं खट्त्रिंशत् तत्त्वेषु
महाभूतेषु पंचमहाभूतानां विकारेषु द्विशताधिकविंशत्यधिकद्विशतभुवनेषु कालाग्न्यादि शिवान्तेषु भुवनेषु तत्तदाकारतां परिणता भगवान् शिव एव स्वात्मानं तत्तदाकारतया विभर्ति इति उक्तम्। इत्थं शिवः बोधमयः, शिवः ज्ञप्तिमात्रः बोधमात्रः, स एव परनिवृत्तिः पूर्णत्वात् शिव एव एकान्ततः सर्वेषां सृष्टि परनिवृत्तिः पूर्णात्मकः ज्ञप्तिमात्रः वेद्यात्मकः सैव च उन्मुखतां याति, सैव शिवः स्वयं स्वात्मानं जानाति। स्वेच्छा ज्ञान क्रियात्मतां सैव इच्छा ज्ञान क्रियात्मतां प्राप्तः उन्मुखतां याति, औन्मुख्यं याति। उन्मुखं पुरा अस्माभिः मीमांसितं। ये निस्तरंग नदी ही तरंगतां याति, तस्य औन्मुख्यं नाम निस्तरंग तडागादौ यदि यदानीं दृष्टिः दीयते तस्यैव औन्मुख्यम् इति नाम। सैव शाक्त शरीरादि नारकान्तं हि भूतता। सैव शक्ति शरीरं शाक्तं यत्किमपि भवति ज्ञानेच्छा क्रियादि तादात्म्येन नरकान्तेषु यः भवति स नरकान्ते एव। नारकिणः अपि शिव एव। नरके ये निरये खेदखिन्ना ते भी शिवा एव। सैव प्रसूयते स्वचिद्रूप प्रमुखं पार्थिवान्तकं पदार्थत्वेन भगवान् सर्वत्रैव तदात्मता स्वशिवत्वम् इवाजानन् पशवात्म व्यवदेशतः। ये पशवः भवन्ति इतः पशवः मायादि अधस्तनेषु भुवनेषु पशवः भवन्ति। ते पशवः शिवत्वम् इव अजानन्तः। शिवः ज्ञप्तिमात्रः, स्वात्मानं न जानाति इति नास्ति, किन्तु स एव तत्तत् पशवादि तादात्म्यापन्नः पशवादि रूपेण इदानीं स्वात्मानं बिभर्ति, तदानीं स्वशिवत्वम् इव अजानन् जानाति एव, किन्तु तदानीं यदि स्वयं जानाति पशुत्वभावं न प्राप्स्यति। अतएव यथा एकवारं पार्वत्या शप्त्वा सनन्दनादयः शिवम् उत्थायते ब्रह्मलीना आत्मचिन्तने आत्मना सर्वात्मभावम् एव विमर्शन् स्थिताः। तदानीं पार्वत्याः आकृष्टः, पार्वत्याः शप्ताः ते उष्ट्रयोनिम् आपन्नाः। सनक सनत्कुमारादय जीवन्मुक्ताः। तो ते तदानीं तेषां कश्चित् वर्तते, आख्यायिका वर्तते कस्मिंश्चित् ग्रन्थे। ते कथयन्ति इदानीं पशुयोनिम् आपन्नाः ते आत्मनः शिवत्वं तु जानन्ति एव, शिवत्वं प्राप्ताः जानन्ति एव वयं परशिवभूताः, किन्तु पशुवादियोनिम् आपन्ना ते कथयन्ति अत्र महत्सौख्यं स्नानशौचसन्ध्यादिकं किमपि करणीयं न भवति। आत्मनः पशुयोनिम् आपन्नाः ते इवकारेण स्वात्मनः शिवत्वं, शिवः स्वात्मानं तु जानाति एव, किन्तु पशुयोनिम् आपन्नः यदा पशुत्वं यदानीं बिभर्ति तदानीम् इवकारेण स्वशिवत्वम् इव अजानन् पशुत्व व्यपदेशतः तद्रूपेण वा पश्यन् स्थितः शान्त इव क्वचित्। तो ईदृशाः शिवः अपि पशवः अपि कदाचित् बहु शान्ताः भवन्ति, तर्हि एव शान्ताः भवन्ति यतोहि ये मधुसूदन सरस्वती मध्यमा वाक् इति जड़ पशुवादिषु अपि मध्यमा वाक् पश्यन्ती वाक् भवति, व्याप्नोति। शिवः पश्यन्ती वाक् रूपेण तेषु अपि व्याप्नोति। पशवः अपि क्वचित् शान्तः भवति और तदानीम् आत्मनः शिवत्वं जानाति। यदानीं पशुभावम् आपद्यते तदानीं सः आत्मनः शिवत्वं न जानाति, स्वभावम् आच्छादयति, प्रच्छादयति। केवलेश दृढत्वेन क्वचित् केवल सम्भूता, अप्रबुद्धो निष्कलश्च क्वचित् प्रलय केवली। यदानीम् अप्रबुद्धः क्वचित् तस्य ईश्वरत्वं दृढं भवति, कदाचित् केवलं सम्भूता भवति, स्वसंविदाकारतया अवतिष्ठति, कदाचित् अप्रबुद्धः भवति, कदाचित् निष्कलः भवति, कदाचित् प्रलय केवली भवति, कदाचित् आत्मानं जानाति, विकलवत् क्वचित् विज्ञान केवली भवति। अर्थात सर्वासु अवस्थासु तत्तद् भुवन संबंधेषु ये केचन सन्ति जातयः तत्तत् तादात्म्यापन्नः भगवान् शिव एव स्वयं स्वात्मानं
बिभर्ति तत्तद् रूपं बिभर्ति क्वचित् स्वात्मानं विस्मारयन् इव स्थितः क्वचित् आत्मानं स्मरन् यथा योगिनां तु विशेषोऽस्मिन् भवति सावधानता योगिनः आत्मनः शिवत्वं कदानीमपि न विस्मारयन्ति तद्वत् पशुर्योनिमापन्नः स्वात्मानः शिवत्वं विस्मारयन्नपि शिवः स्वयं स्वसंविदाकारतया स्वात्मानं जानाति एव स्वप्रकाशात्मकत्वेन जानाति एव किञ्चित् अवतिष्ठति योगिनाम् इच्छया तद्वत् नाना रूपोपपत्तिता न चास्ति साधनं किंचित मृदादीच्छां विना प्रभो यथा योगिनः तो अत्र योगिना किमिह किं काल किं कायः सकलु किमुपादानम् इति तत्वत् शिवस्य कश्चित् उपादानं निमित्तम् निमित्तम् और कश्चित् उपादानं न अपेक्षते शिवस्य शिवः मायया यथा योगिनः विश्वं दर्पण दृश्यमान नगरी तुल्यं निजांतर्गतं पश्यन् आत्मनि मायया इव बहिरिव पश्यन् आत्मनि मायया बहिरिवोद्भूतं यथा योगिनः मायया एक योग कायं निर्मान्ति ये योगिनः सन्ति तेषाम् एक इसमें श्रीचक्रे ये प्राकाम्य सिद्धि तत्तत् प्राकाम्य सिद्धि अर्चिते प्राकाम्य सिद्धि बहिर्दशारे अंतर्दशारे सा प्राकाम्य सिद्धि इदानीं तस्मिन् विधौ सिद्धः प्ररोचितः योगी नानाकारतां प्राप्नोति एक एव सन् एकस्मिन् एव स्थाने स्थितः योगी अनेक कायव्यूह निर्माणं भवति तस्य पातञ्जलेषु योगसूत्रे कायव्यूह निर्माणम् इति संज्ञा भवति कायव्यूहं निर्माय योगिनः यथा नानारूपतां प्राप्नुवन्ति तद्वत् शिवः अपि धरण्यादि शिवादि कालाग्निरुद्रादि शिवान्तेषु भुवनेषु नानारूपेण वर्तमानः विराजते न चास्ति साधनं तत्र यदि इति चेत् यथा घटादि निर्माणाय मृद चक्र दंड कुलालादि अपेक्षा भवति तद्वत् शिवस्य अपेक्षा न भवति शिवः सत्यसंकल्पः सत्यसंकल्पेनैव इच्छा मात्रेण स शिवः स्वयं जगदाद्याकारेण स्वात्मानं परिणमति जगदाद्याकारेण स्वयं स्वात्मानं अत्र परिणामः न स्फारः भवति उन्मीलयति अच्छा उन्मीलयति उन्मीलनं भवति स्फुरत्ता इत्यादि रूपेण तत् श्वः वयं नाना स्फुरणात्मकं भगवन्तं दक्षिणामूर्तिं श्वः विचारयिष्यामः न चास्य साधनं किंचित मृदादि इच्छां विना प्रभो मृदादि साधनं प्रभोः न अपेक्षन्ते तथा भगवदिच्छैव तथात्वेन प्रजायते इच्छा सत्यसंकल्पत्वात् इच्छा मात्रेण एव शिवः शिवादि पृथिव्यन्तम और कालाग्न्यादि शिवांतम और पृथिव्यादि पंचभूतात्मकं निवृत्त्यादि कलात्मकत्वं स्वयं स्वात्मानं बिभर्ति तत्तत् रूपं बिभर्ति धारयति दृश्यन्ते यत्र इच्छातो भावाभीत्यादि योगतः तत्र मिथ्या स्वरूपं चेत् स्थाप्यग्रे सत्यता ईदृशां क्रोध कामशोक भयादि योगात् चेते भावा पुरस्परन्तु दृश्यन्ते तत्र भगवदिच्छैव कारणम् यदि भगवदिच्छाया अनुगति यत्र न स्यात् तर्हि कामशोक भय इत्यादीनां प्रतीतिरेव न स्यात् तावत्यंशे भावना अवशाद ईश्वरता वेशात् तत्तद् काम शोक भय क्रोधादि वशात् ईश्वरता एव आविष्टः ईश्वरे असति ईश्वरस्य सत्तायाः असति काम क्रोधादीनां प्रतीतिरेव न स्यात् न च तत्र चौरादयो मिथ्यारूपा भान्ति यतो अग्रे सत्यत्वमीदृशानाम् अवश्यमेव स्थापनीयम् तो येषु आसु असु काम क्रोधादि यद् पुरा प्रोक्तं भयदर्शनादि विधौ या इच्छाया प्रथमा त्रुटिः भवति तत्वत् भीत्यादि योगे पुरा तत्र दरदर्शनम् इति प्रोक्तम् अस्माभिः तो दरदर्शने तर्ह्येव इच्छाया प्रथमा त्रुटिः दृश्यते कथं दृश्यते यतोहि तत्र भगवदिच्छा एव कारणम्
इच्छाया प्रथमा त्रुटिः ज्ञानेच्छा क्रियादीनाम् एकलोलता तदानीं भवति तर्ह्येव भवति यतो हि भगवतीच्छा तत्र वर्धमाना अनुगता वर्तते। एवं सर्वेषु भावेषु अग्रे किंचित उपरि क्रियता एवं सर्वेषु भावेषु यथा सा शिवरूपता निरूपता निवृत्तिर्वा शक्तित्रतय योगता सचित्वं संस्थितं नित्यं कथनीयं तथाग्रतः। एवं सर्वेषु भावेषु सा शिवरूपता यथा एवं सर्वेषु भावेषु यथा सा शिवरूपता यथा सा शिवरूपता सर्वेषु भावेषु शिवरूपता भावेषु निरूपता निवृत्तिर्वा शक्तित्रतयोगिता शिव शिवस्य सर्वभावेषु शिवरूपता निरूपता यदानीं शिवः निरूपः अर्थात रूपाद्यतीतः भवति निवृत्तिर्वा व्याप्नोति शक्तित्रतयोगिता ज्ञानेच्छा क्रियादि तादात्म्यापन्नः सचित्तं संस्थितं नित्यं कथनीयं तथाग्रतः। ये अग्रे अग्रतो अवश्यमेव तत् कथनीयं तस्य मीमांसा अनिवार्यं भवति। एवं सर्वपदार्थानाम् अग्रतः इति येषां शैल्याम् अग्रतः कथनीयम् अवश्यमेव कथनीयम् एवं सर्वपदार्थानां समैव शिवता स्थिता परापरादि भेदोत्र श्रद्धानैः उदारता। ये अत्र शिवस्य सर्वव्यापकत्व विषये श्रद्धानाः सन्ति शिवस्य सर्वात्मत्व विषये यत् पुरा प्रोक्तम् आत्मैव सर्वभावानां तत्र शिवस्य सर्वात्मत्व विषये ये श्रद्धाविताः तेषां सर्वपदार्थानां समैव शिवता स्थिताः। शिव एव अखण्डैकरसाकारतया समत्वेन सदोदितः शिवः तासु सर्वपदार्थेषु स्थितः परापरादि भेदोत्र अत्र परत्वं यदि निरूप इत्यादि विधौ यद्वा निर्वृत्ति रूपः परः और शक्ति त्रितय संयोगेन अपरः। तो सर्वत्र अवस्थासु शिवस्य एव स्थितिः अपेक्षते। तत्र श्रद्धामात्रेण उपपत्तिरहितेन जन्तूनां न तु वस्तूनां शुद्धिरशुद्धिर्वा क्वचित्। ये श्रद्धामात्रेण उपपत्तिरहितानां शुद्धि कश्चित् वस्तुगत्या शुद्धम् अशुद्धं वा न भवति। वस्तुगत्या एव कश्चित् शुद्धम् अशुद्धं वा न भवति तत्तत् श्रद्धया भवति। केशादीनि अशुद्धं भवति किन्तु केश चामरव्यजने बालव्यजने बहु शुद्धं मन्यते। शङ्खस्य अस्तित्वेन अस्थि भवति शङ्खः अशुद्धं भवति सर्वो जनः मुखसंयोगं करोति कथं करोति तत्र श्रद्धानाः शङ्खस्य किं शङ्खः पवित्रं मन्यते शङ्खध्वनि पवित्रं मन्यते अतः सर्वो जनाः श्रद्धावशात् मुखेन संयुञ्जानाः अपि सर्वो जनाः तत्र जुगुप्सादिकं न भवति। एवं भेदात्मकं नित्यं शिवतत्त्वम् अनन्तकं तथा तस्य व्यवस्थानात् नानारूपेऽपि सत्यता। एवं नानाविधः प्रसृतः शिवः नाना स्वयं न भवति एकैव तिष्ठति। भेदात्मकं नित्यं शिवतत्त्वम् अनन्तकम् अनन्तरूपः शिवः भवति तथा तस्य व्यवस्थानात् अनन्तरूपेण व्यवस्थानात् नानारूपेऽपि शिवस्य एकत्वं सत्यत्वं सदैव वरीवर्ति। एवं व्यवस्थानस्वभावात् तस्य परमेश्वरे नानारूपेऽपि विश्वस्मिन् सत्यता एव इति विश्वरूपेण अत्र यथा अस्माभिः मिथ्यात्वं यत् मिथ्यात्वम् अस्माभिः यत् वेदान्तिभिः मिथ्यात्वं यद् भवति तादृशं मिथ्यात्वम् अत्र नास्ति। अधिष्ठानस्य सत्यत्वम् अधिष्ठानभूतस्य शिवस्य सत्यत्वं सदैव वरीवर्ति यतो व्यवस्थानस्वभावत्वात् शिवस्य स्वभाव एव एषः यत् सः शिवादि कालाग्न्यन्तम् अन्तेषु भुवनेषु तत्तत् निवासेषु निवासीनाम् आकारतया स्वात्मानं बिभर्ति नानाविधां क्रीडां करोति। एवं तासु क्रीडासु अनुग्रहः अपि पूर्वं मीमांसितं। शिव एव स्वयं स्वात्मानं शिवत्वेन जानाति। यावत् न जानाति तावत् स स्वयं स्वकीयं स्वभावम् आच्छादयन् स्थितः इति शिवदृष्टौ श्रीमदुत्पलदेव प्रभुपाद विनिर्मितायां वृत्तौ प्रथमम् आनिकं समाप्तम्। ओम विश्वं दर्पण दृश्यमान तुल्यं निजान्तर्गतं
पश्यन्नात्मने मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्भयम् स्वात्मानमेवाद्वयं तस्मै तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नम इदं श्रीदक्षिणा। श्रीदक्षिणामूर्तये। ओम शांति शांति। शान्तिः नारायण। शान्तिः। अद्य किमपि विलम्बः जातं भवतां कृते नहीं श्रीचरण। क्षमापि। श्रीचरण श्वः श्वः भविष्यति वा? आम्, श्वः अष्टमी वर्तते। अष्टमी वर्तते। द्वितीयम् आहनिकं किञ्चित् आरभ्य द्वित्रि श्लोकाः मीमांस्यन्ते। तदनन्तरं पूजनं भविष्यति। इदानीम् आतुरीपि शक्यते, यतोहि पूजायाः कृते उपस्करणानि पुष्पादीनि न मिलन्ति। दिल्लिकायां मिलन्ति वा? तत्र रामसलाई महोदयानां कश्चन शिष्यः एव आनयिष्यति सः। दुग्धादिकं मिले चेत् अत्र यदि मिलिष्यन्ति वयमपि पूजां करिष्यामः। नो चेत् ये सर्वं शिवः अस्मिन् आत्मनः शिवोऽहम् इति भावयन् या अस्माभिः पूजा क्रियते, अस्मदादिभिः क्रियते, तत्र श्रीचक्रे सर्वेषां भुवनानां तत्त्वानां शिव एव शक्त्या संयुक्तः येषु येषु आकारेषु वर्तमानः इति मनसि सङ्केतत्रयं भवता तत्र अधिगतं। सङ्केतत्रयं योगिनी हृदयम् इति ग्रन्थे सङ्केतत्रयं वर्तते। सङ्केतत्रयं मनसि निधाय इदानीं श्रीचक्रार्चनं क्रियते। यावत् बिन्दुचक्रं प्राप्यते तावत् परमा निर्वृत्तिः प्राप्यते। शिवसद्भावः शिवेन स्वात्मा भेदेन अभ्युपगमाञ्जसैव जायते। आनन्दस्य च उद्रेकः भवति। तर्ह्येवाह उपासना व्यसनिता। कुत्रापि तदुपासना व्यसनिता हे देवी मा शाम्यतु। यथा मैरीय और ताम्बूल तमाल इत्यादीनां व्यसनिता भवति, तदैव देव्याः उपासना व्यसनिता भवति। उपासनानुरागः हे देवी कुत्रापि मा शाम्यतु। ये रामसलाई महाभागाः न दृश्यन्ते इदानीम् आसन् क्वचित् इदानीं नैव निर्गताः इति मन्ये। अच्छा, शोभनं। नारायण प्रणमामः। नारायण नारायण। सर दिवाकर जी।